शनकादिऋषिभिः कृतं वाराहैस्तोत्रं ऋषयौचुः नमस्ते देवदेवाय ब्रह्मणे परमेष्ठिने पुरुषाय पुराणाय शाश्वताय जयाय च नमः स्वयं तुभ्यं सर्वार्थवेदिने नमो हिरण्यगर्भाय भेधसे परमात्मने नमस्ते वासुदेवाय विष्णवे विश्वयोनये नारायणाय देवाय देवानां हितकारिणे नमोऽस्तुते चतुर्वक्त्रे सारङ्गचक्रासिधारिणे सर्वभूतात्मभूताय कूटस्थाय नमो नमः नमो वेदरहस्याय नमस्ते वेदयोनये नमो बुद्धाय शुद्धाय नमस्ते ज्ञानरूपिणे नमोस्त्वानन्दरूपाय साक्षिणे जगतां नमः अनन्ताय प्रमेयाय कार्याय करणाय च नमस्ते पञ्चभूताय पञ्चभूतात्मने नमः नमो मूलप्रकृतये मायारूपाय ते नमः नमोस्तु ते वहाय नमस्ते रूपिणे नमो योगाधिगम्याय नम संकर्षणये नमस्त्रिमूर्त तोभ्यं त्रिधाम्ने दिव्य तेजसे नमः सिय पूज्याय गुणत्रय विभागिने नमोस्वादिवर्णा नमस्ते पद्मयोनये नमो मूर्ताय मूर्ताय माधवाय नमो नमः त्वयैव श्रेष्ठमखिलं त्वय्येव लयमेष्यति पालयैतज्जगत् सर्वं त्राता त्वं शरणं गतिः इत्थं स भगवान् विष्णुः शनकाद्यैरभिष्टुतः प्रसादमकरोत्तेषां वराहवपुरेश्वरः ऋषयौचुः नमस्ते देवदेवाय ब्रह्मणे परमेष्ठिने पुरुषाय पुराणाय शाश्वताय जयाय च नमः स्वयं भुवे तुभ्यं स्रष्टे सर्वार्थवेदिने नमो हिरण्यगर्भाय भेधसे परमात्मने नमस्ते वासुदेवाय विष्णवे विश्वयोनये नारायणाय देवाय देवानां हितकारिणे नमोऽस्तुते चतुर्वक्त्रे सारङ्गचक्रासिधारिणे सर्वभूतात्मभूताय कूटस्थाय नमो नमः नमो, नमो वेदरहस्याय नमस्ते वेदयोनये नमो बुद्धाय शुद्धाय नमस्ते ज्ञानरूपिणे नमोस्त्वानन्दरूपाय साक्षिणे जगतां नमः अनन्ताय प्रमेयाय कार्याय करणाय च नमस्ते पञ्चभूताय पञ्चभूतात्मने नमः नमो मूलप्रकृतये मायारूपाय ते नमः नमोस्तु ते वहाय नमस्ते मत्स्यू नमो योगाधिगम्याय नम संकर्षणये नमस्त्रिमूर्त तोभ्यं त्रिधाम्ने दिव्य तेजसे नमः सिय पूज्याय गुणत्रय विभागिने नमोस्वादिवर्णा नमस्ते पद्मन नमो मूर्ताय मूर्ताय माधवाय नमो नमः त्वयैव श्रेष्ठमखिलं त्वय्येव लयमेष्यति पालयैतज्जगत्सर्वं त्राता त्वं शरणं गतिः इत्थं स भगवान् विष्णुः शनकाद्यैरभिष्टुतः प्रसादमकरोत्तेषाम् वराहवपुरेश्वरः ऋषयौचुः नमस्ते देवदेवाय ब्रह्मणे परमेष्ठिने पुरुषाय पुराणाय शाश्वताय जयाय च नमः स्वयंभुवे तुभ्यं सृष्टे सर्वार्थवेदिने नमो हिरण्यगर्भाय भेधसे परमात्मने नमस्ते वासुदेवाय विष्णवे विश्वयोनये नारायणाय देवाय देवानां हितकारिणे नमो स्तुते चतुर्वक्त्रे सारङ्गचक्रासिधारिणे सर्वभूतात्मभूताय कूटस्थाय नमो नमः नमो वेदरहस्याय नमस्ते वेदयोनये नमो बुद्धाय शुद्धाय नमस्ते ज्ञानरूपिणे नमोस्त्वानन्दरूपाय साक्षिणे जगतां नमः अनन्ताय प्रमेयाय कार्याय करणाय च नमस्ते पञ्चभूताय पञ्चभूतात्मने नमः नमो मूलप्रकृतये मायारूपाय ते नमः नमोस्तु ते वहाय नमस्ते मत्णे नमो योगाधिगम्याय नम संकर्षणये नमस्त्रिमूर्त तोभ्यं त्रिधाम्ने दिव्य तेजसे नमः सिय पूज्याय गुणत्रय विभागिने नमोस्वादिवर्णा नमस्ते पद्मोन नमो मूर्ताय मूर्ताय माधवाय नमो नमः त्वयैव श्रेष्ठमखिलं त्वय्येव लयमेष्यति पालयैतज्जगत् सर्वं त्राता त्वं शरणं गतिः इत्थं स भगवान् विष्णुः शनकाद्यैरभिष्टुतः प्रसादमकरोत्तेषां वराहवपुरेश्वरः ऋषयौचुः नमस्ते देवदेवाय ब्रह्मणे परमेष्ठिने पुरुषाय पुराणाय शाश्वताय जयाय च नमः स्वयंभुवे तुभ्यं सृष्टे सर्वार्थवेदिने नमो हिरण्यगर्भाय भेधसे परमात्मने नमस्ते वासुदेवाय विष्णवे विश्वयोनये नारायणाय देवाय देवानां हितकारिणे नमोऽस्तुते चतुर्वक्त्रे सारङ्गचक्रासिधारिणे सर्वभूतात्मभूताय कूटस्थाय नमो नमः नमो, नमो वेदरहस्याय नमस्ते वेदयोनये नमो बुद्धाय शुद्धाय नमस्ते ज्ञानरूपिणे नमोस्त्वानन्दरूपाय साक्षिणे जगतां नमः अनन्ताय प्रमेयाय कार्याय करणाय च नमस्ते पञ्चभूताय पञ्चभूतात्मने नमः नमो मूलप्रकृतये मायारूपाय ते नमः नमोस्त ते वहाय नमस्ते रूपिणे नमो नमः नम संकर्षणये नमस्त्रिमूर्त तोभ्यं त्रिधाम्ने दिव्य तेजसे नमः सिय पूज्याय गुणत्रय विभागिने नमोस्वादिवर्णा नमस्ते पद्मोन नमो मूर्ताय मूर्ताय माधवाय नमो नमः त्वयैव श्रेष्ठमखिलं त्वय्येव लयमेष्यति पालयैतज्जगत् सर्वं त्राता त्वं शरणं गतिः इत्थं स भगवान् विष्णुः शनकाद्यैरभिष्टुतः प्रसादमकरोत्तेषां वराहवपुरेश्वरः ऋषयौचुः नमस्ते देवदेवाय ब्रह्मणे परमेष्ठिने पुरुषाय पुराणाय शाश्वताय जयाय च नमः स्वयं भुवे तुभ्यं स्रष्टे सर्वार्थवेदिने नमो हिरण्यगर्भाय भेधसे परमात्मने नमस्ते वासुदेवाय विष्णवे विश्वयोनये नारायणाय देवाय देवानां हितकारिणे नमोऽस्तुते चतुर्वक्त्रे सारङ्गचक्रासिधारिणे सर्वभूतात्मभूताय कूटस्थाय नमो नमः नमो वेदरहस्याय नमस्ते वेदयोनये नमो बुद्धाय शुद्धाय नमस्ते ज्ञानरूपिणे नमोस्त्वानन्दरूपाय साक्षिणे जगतां नमः अनन्ताय प्रमेयाय कार्याय करणाय च नमस्ते पञ्चभूताय पञ्चभूतात्मने नमः नमो मूलप्रकृतये मायारूपाय ते नमः नमोस्तु ते वहाय नमस्ते मत्स्यणे नमो योगाधिगम्याय नम संकर्षणय त्रिधाम्ने दिव्य तेजसे नमः सिय पूज्याय गुणत्रय विभागिने नमोस्वादिवर्णा नमस्ते पद्मन नमो मूर्ताय मूर्ताय माधवाय नमो नमः त्वयैव श्रेष्ठमखिलं त्वय्येव लयमेष्यति पालयैतज्जगत्सर्वं त्राता त्वं शरणं गतिः इत्थं स भगवान् विष्णुः शनकाद्यैरभिष्टुतः प्रसादमकरोत्तेषां वराहवपुरेश्वरः ऋषयौचुः नमस्ते देवदेवाय ब्रह्मणे परमेष्ठिने पुरुषाय पुराणाय शाश्वताय जयाय च नमः स्वयम्भुवे तुभ्यं सृष्टे सर्वार्थवेदिने नमो हिरण्यगर्भाय वेधसे परमात्मने नमस्ते वासुदेवाय विष्णवे विश्वयोनये नारायणाय देवाय देवानां हितकारिणे नमोऽस्तुते चतुर्वक्त्रे सारङ्गचक्रासिधारिणे सर्वभूतात्मभूताय कूटस्थाय नमो नमः नमो, नमो वेदरहस्याय नमस्ते वेदयोनये नमो बुद्धाय शुद्धाय नमस्ते ज्ञानरूपिणे नमोस्त्वानन्दरूपाय साक्षिणे जगतां नमः अनन्ताय प्रमेयाय कार्याय करणाय च नमस्ते पञ्चभूताय पञ्चभूतात्मने नमः नमो मूलप्रकृतये मायारूपाय ते नमः नमोस्तु ते वहाय नमस्ते रूपिणे नमो योगाधिगम्याय नम संकर्षणये नमस्त्रूर्तभ्यं त्रिधाम्ने दिव्य तेजसे नमः सिय पूज्याय गुणत्रय विभागिने नमोस्वादिवर्णा नमस्ते पद्मोन नमो मूर्ताय मूर्ताय माधवाय नमो नमः त्वयैव श्रेष्ठमखिलं त्वय्येव लयमेष्यति पालयै तज्जगत्सर्वं त्राता त्वं शरणं गतिः इत्थं स भगवान् विष्णुः शनकाद्यैरभिष्टुतः प्रसादमकरोत्तेषां वराहवपुरेश्वरः ऋषयौचुः नमस्ते देवदेवाय ब्रह्मणे परमेष्ठिने पुरुषाय पुराणाय शाश्वताय जयाय च नमः स्वयं भुवे तुभ्यं सृष्टे सर्वार्थवेदिने नमो हिरण्यगर्भाय भेधसे परमात्मने नमस्ते वासुदेवाय विष्णवे विश्वयोनये नारायणाय देवाय देवानां हितकारिणे नमोऽस्तुते चतुर्वक्त्रे सारङ्गचक्रासिधारिणे सर्वभूतात्मभूताय कूटस्थाय नमो नमः नमो, नमो वेदरहस्याय नमस्ते वेदयोनये नमो बुद्धाय शुद्धाय नमस्ते ज्ञानरूपिणे नमोस्त्वानन्दरूपाय साक्षिणे जगतां नमः अनन्ताय प्रमेयाय कार्याय करणाय च नमस्ते पञ्चभूताय पञ्चभूतात्मने नमः नमो मूलप्रकृतये मायारूपाय ते नमः नमोस्तु ते वहाय नमस्ते रूपिणे नमो योगाधिगम्याय नम संकर्षणय नमस्त्रिमूर्तभ्यं त्रिधाम्ने दिव्य तेजसे नमः सिद्धाय पूज्याय गुणत्रय विभागिने नमोस्वादिवर्णा नमस्ते पद्मन नमो मूर्ताय मूर्ताय माधवाय नमो नमः त्वयैव श्रेष्ठमखिलं त्वय्येव लयमेष्यति पालयैतज्जगत् सर्वं त्राता त्वं शरणं गतिः इत्थं स भगवान् विष्णुः शनकाद्यैरभिष्टुतः प्रसादमकरोत्तेषां वराहवपुरेश्वरः ऋषयौचुः नमस्ते देवदेवाय ब्रह्मणे परमेष्ठिने पुरुषाय पुराणाय शाश्वताय जयाय च नमः स्वयं भुवे तुभ्यं स्रष्टे सर्वार्थवेदिने नमो हिरण्यगर्भाय भेधसे परमात्मने नमस्ते वासुदेवाय विष्णवे विश्वयोनये नारायणाय देवाय देवानां हितकारिणे नमोऽस्तुते चतुर्वक्त्रे सारङ्गचक्रासिधारिणे सर्वभूतात्मभूताय कूटस्थाय नमो नमः नमो, नमो वेदरहस्याय नमस्ते वेदयोनये नमो बुद्धाय शुद्धाय नमस्ते ज्ञानरूपिणे नमोस्त्वानन्दरूपाय साक्षिणे जगतां नमः अनन्ताय प्रमेयाय कार्याय करणाय च नमस्ते पञ्चभूताय पञ्चभूतात्मने नमः नमो मूलप्रकृतये मायारूपाय ते नमः नमोस्तु ते वहाय नमस्ते मत्स्यणे नमो योगाधिगम्याय नम संकर्षण ते नमस्त्रूर्त्यं धाम दिव्य तेजसे नम सिय पूज्याय गुणत्रय विभागिने नमोस्वादिवर्णा नमस्ते पद्मन नमो मूर्ताय मूर्ताय माधवाय नमो नमः त्वयैव श्रेष्ठमखिलं त्वय्येव लयमेष्यति पालयैतज्जगत्सर्वं त्राता त्वं शरणं गतिः इत्थं स भगवान् विष्णुः शनकाद्यैरभिष्टुतः प्रसादमकरोत्तेषाम् वराहवपुरेश्वरः ऋषयौचुः नमस्ते देवदेवाय ब्रह्मणे परमेष्ठिने पुरुषाय पुराणाय शाश्वताय जयाय च नमः स्वयं भुवे तुभ्यं सृष्टे सर्वार्थवेदिने नमो हिरण्यगर्भाय भेधसे परमात्मने नमस्ते वासुदेवाय विष्णवे विश्वयोनये नारायणाय देवाय देवानां हितकारिणे नमोऽस्तुते चतुर्वक्त्रे सारङ्गचक्रासिधारिणे सर्वभूतात्मभूताय कूटस्थाय नमो नमः नमो वेदरहस्याय नमस्ते वेदयोनये नमो बुद्धाय शुद्धाय नमस्ते ज्ञानरूपिणे नमोस्त्वानन्दरूपाय साक्षिणे जगतां नमः अनन्ताय प्रमेयाय कार्याय करणाय च नमस्ते पञ्चभूताय पञ्चभूतात्मने नमः नमो मूलप्रकृतये मायारूपाय ते नमः नमोस्तु ते वहाय नमस्ते रूपिणे नमो योगाधिगम्याय नम संकर्षणये नमस्त्रिमूर्त तोभ्यं त्रिधाम्ने दिव्य तेजसे नमः सिय पूज्याय गुणत्रय विभागिने नमोस्वादिवर्णा नमस्ते पद्मयोनये नमो मूर्ताय मूर्ताय माधवाय नमो नमः त्वयैव श्रेष्ठमखिलं त्वय्येव लयमेष्यति पालयैतज्जगत् सर्वं त्राता त्वं शरणं गतिः इत्थं स भगवान् विष्णुः शनकाद्यैरभिष्टुतः प्रसादमकरोत्तेषां वराहवपुरेश्वरः ऋषयौचुः नमस्ते देवदेवाय ब्रह्मणे परमेष्ठिने पुरुषाय पुराणाय शाश्वताय जयाय च नमः स्वयं भुवे तुभ्यं सृष्टे सर्वार्थवेदिने नमो हिरण्यगर्भाय भेधसे परमात्मने नमस्ते वासुदेवाय विष्णवे विश्वयोनये नारायणाय देवाय देवानां हितकारिणे नमोऽस्तुते चतुर्वक्त्रे सारङ्गचक्रासिधारिणे सर्वभूतात्मभूताय कूटस्थाय नमो नमः नमो, नमो वेदरहस्याय नमस्ते वेदयोनये नमो बुद्धाय शुद्धाय नमस्ते ज्ञानरूपिणे नमोस्त्वानन्दरूपाय साक्षिणे जगतां नमः अनन्ताय प्रमेयाय कार्याय करणाय च नमस्ते पञ्चभूताय पञ्चभूतात्मने नमः नमो मूलप्रकृतये मायारूपाय ते नमः नमोस्तु ते वहाय नमस्ते रूपिणे नमो योगाधिगम्याय नम संकर्षणय नमस्त्रिमूर्तभ्यं त्रिधाम्ने दिव्य तेजसे नमः सिद्धाय पूज्याय गुणत्रय विभागिने नमोस्वादिवर्णा नमस्ते पद्मोन नमो मूर्ताय मूर्ताय माधवाय नमो नमः त्वयैव श्रेष्ठमखिलं त्वय्येव लयमेष्यति पालयैतज्जगत् सर्वं त्राता त्वं शरणं गतिः इत्थं स भगवान् विष्णुः शनकाद्यैरभिष्टुतः प्रसादमकरोत्तेषां वराहवपुरेश्वरः ऋषयौचुः नमस्ते देवदेवाय ब्रह्मणे परमेष्ठिने पुरुषाय पुराणाय शाश्वताय जयाय च नमः स्वयं भुवे तुभ्यं स्रष्टे सर्वार्थवेदिने नमो हिरण्यगर्भाय भेधसे परमात्मने नमस्ते वासुदेवाय विष्णवे विश्वयोनये नारायणाय देवाय देवानां हितकारिणे नमोऽस्तुते चतुर्वक्त्रे सारङ्गचक्रासिधारिणे सर्वभूतात्मभूताय कूटस्थाय नमो नमः नमो, नमो वेदरहस्याय नमस्ते वेदयोनये नमो बुद्धाय शुद्धाय नमस्ते ज्ञानरूपिणे नमोस्त्वानन्दरूपाय साक्षिणे जगतां नमः अनन्ताय प्रमेयाय कार्याय करणाय च नमस्ते पञ्चभूताय पञ्चभूतात्मने नमः नमो मूलप्रकृतये मायारूपाय ते नमः नमोस्तु ते वहाय नमस्ते मत्स्यू नमो योगाधिगम्याय नमः संकर्षण ते नमस्त्रिमूर्त तोभ्यं धाम दिव्य तेजसे नमः सिय पूज्याय गुणत्रय विभागिने नमोस्वादिवर्णा नमस्ते पद्मन नमो मूर्ताय मूर्ताय माधवाय नमो नमः त्वयैव श्रेष्ठमखिलं त्वय्येव लयमेष्यति पालयैतज्जगत्सर्वं त्राता त्वं शरणं गतिः इत्थं स भगवान् विष्णुः शनकाद्यैरभिष्टुतः प्रसादमकरोत्तेषाम् राह वपुरेश्वर कूर्म पुराणे श्री का ऋषि कृतम वराह स्त्रोत्र जय जय श्री विष्णुआर्पणमस्तु आज के दिन इस स्तोत्र को श्रवण करने से सभी प्रकार के संकट दूर होते हैं आप पाठ श्रवण करें यदि हमारे चैनल में नए हैं तो चैनल को सब्सक्राइब करें वीडियो शेयर करें लाइक करें जय श्री हरि